सीता तद्वचनं श्रुत्वा पूर्णचन्द्रनिभानना हनूमन्तमुवाचेदं धर्मार्थसहितं वचः। अमृतं विषसंसृष्टं त्वया वानरभाषितं यच्च नान्यमनारामो यच्च शोकपरायणः। ऐश्वर्ये वा सुविस्तीर्णे व्यसने वा सुदारुणे रज्ज्वेव पुरुषं बद्ध्वा कृतान्तः परिकर्षति विधिर्नूनमसंहार्यः प्राणिनां प्लवगोत्तम सौमित्रिं मां च रामं च व्यसनैः मोहितान्। शोकस्यास्य कदा पारं राघवोऽधिगमिष्यति प्लवमानः परिश्रान्तो हतनौः सागरे यथा राक्षसानां वधं कृत्वा सूदयित्वा च रावणं लङ्कामुन्मूलितां कृत्वा कदा द्रक्ष्यति मां पतिः। स वाच्यः सन्त्वरस्वेति यावदेव न पूर्यते अयं संवत्सरः कालस्तावद्धि मम जीवितम् वर्तते दशमो मासो द्वौ तु शेषो प्लवङ्गमा रावणेन नृशंसेन समयो यत्कृतो मम विभीषणेन च भ्रात्रा मम निर्यातनं प्रति अनुनीतप्रयत्नेन न च तत्कुरुते मतिम् मम प्रतिप्रदानं हि रावणस्य न रोचते रावणं मार्गते सङ्ख्ये मृत्युः कालवशं गतम्। ज्येष्ठा कन्या नला नाम विभीषणसुता कपे तया ममेदमाख्यातं मात्रा प्रहितया स्वयम् असंशयं हरिश्रेष्ठ क्षिप्रं मां प्राप्स्यते पतिः अन्तरात्मा च मे शुद्धः तस्मिन् च बहवो गुणाः। उत्साहः पौरुषं सत्त्वमानृशंस्यं कृतज्ञता विक्रमश्च प्रभावश्च सन्ति वानरराघवे 14 सहस्राणि राक्षसानां जघानयः जनस्थाने विना भ्रात्रा शत्रुः नोद्विजेत् न स शक्यस्तुरयितुं व्यसनैः पुरुषर्षभः अहं तस्य प्रभावज्ञा शक्रस्येव पुलोमजा शरजालांशुमान् शूरः कपे रामदिवाकरः शत्रुरक्षोमयं तोयमुपशोषं नयिष्यति इति सञ्जल्पमानां तां रामार्थे शोककर्शिताम् अश्रुसम्पूर्णनयनामुवाच वचनं कपिः श्रुत्वैव तु वचो मह्यं क्षिप्रमेष्यति राघवः चमूं प्रकर्षन्महतीं हर्युक्षगणसङ्कुलाम्। अथवा मोचयिष्यामि त्वामद्यैव वरानने अस्माद्दुःखादुपारोह मम पृष्ठमनिन्दिते त्वां हि पृष्ठगतं कृत्वा सन्तरिष्यामि सागरं शक्तिरस्ति हि मे वोढुं लङ्कामपि सरावणम्। अहं प्रस्रवणस्थाय राघवायाद्य मैथिले प्रापयिष्यामि शक्राय हव्यं हुतमिवानलः द्रक्ष्यस्यद्यैव वैदेही राघवं सलक्ष्मणं व्यवसाय समायुक्तं विष्णुं दैत्यवधे यथा। त्वद्दर्शनकृतोत्साहमाश्रमस्थं महाबलम् पुरन्दरनिवासिनं नागराजस्य मूर्धनि पृष्ठमारोह मे देवी मा विकाङ्क्षस्व शोभने योगमन्विच्छ रामेण शशाङ्केनेव रोहिणी। कथयन्त्येव चन्द्रेण सूर्येण च महर्षिषा मत्पृष्ठमधिरुह्य त्वं तराकाशमहार्णवो न हि मे सम्प्रयातस्य त्वामितो नयतोऽङ्गने। अनुगन्तुं गतिं शक्ताः सर्वे लङ्कानिवासिनः। यथैवाहमिह प्राप्तस्तथैवाहमसंशयः यास्यामि पश्य वैदेहे त्वामुद्यम्य विहायतम्। मैथिली तु हरिश्रेष्ठा श्रुत्वा वचनमद्भुतम् हर्षविस्मितसर्वाङ्गे हनुमन्तमताब्रवीत्। हनुमन् दूरमध्वानं कथं मां वोढुमिच्छसि? तदेव खलु ते मन्ये कपित्वं हरियूथप। कथं वाल्पशरीरस्त्वं मामितो नेतुमिच्छसि? सकाशं मानवेन्द्रस्य भर्तुर्मे प्लवगर्षभ। सीताया वचनं श्रुत्वा हनुमान् मारुतात्मजः चिन्तयामास लक्ष्मीवान् नवं परिभवं कृतं। न मे जानाति सत्त्वं वा प्रभावं वासितेक्षणा। तस्मात् पश्यतु वैदेही यद्रूपं मम कामतः। इति सञ्चिन्त्य हनुमांस्तदा प्लवगसत्तमः दर्शयामास वैदेह्या स्वरूपमरिमर्दनः। स तस्मात् पादपाद्धीमानाप्लुत्य प्लवगर्षभः ततो वर्धितुमारेभे सीता प्रत्ययकारणात्। मेरुमन्दरसङ्काशो बभौ दीप्तानलप्रभः अग्रतो व्यवतस्थे च सीताया वानरोत्तमः। हरिपर्वतसङ्काशस्ताम्रवक्त्रो महाबलः वज्रदंष्ट्रनखो भीमो वैदेहीमिदमब्रवीत्। स पर्वतवनोद्देशां साट्टप्राकारतोरणां लङ्कामिमां सनाथां वा नयितुं शक्तिरस्ति मे। तरवस्थाप्यतां बुद्धिरलं देवि विकाङ्क्षया विशोकं कुरु वैदेही राघवं सह लक्ष्मणम्। तं दृष्ट्वा भीमसङ्काशमुवाच जनकात्मजा पद्मपत्रविशालाक्षी मारुतशौरसंस्तुतं। तव सत्त्वं बलं चैव विजानामि महाकपे वायोरिव गतिं चैव तेजश्चाग्नेरिवाद्भुतम्। प्राकृतोऽन्यः कथं चेमां भूमिमागन्तुमर्हति? उदधेरप्रमेयस्य पारं वानरपुङ्गव। जानामि गमने शक्तिं नयने चापि ते मम। अवश्यं सम्प्रधार्याशु कार्यसिद्धिर्महात्मनः। अयुक्तं तु कपिश्रेष्ठ मम गन्तुं त्वयानघ। वायुवेगसवेगश्च वेगो मां मोहयेत्तव। अहमाकाशमापन्ना ह्युपर्युपरि सागरं प्रपतेयं हि ते पृष्ठाद् भयाद्वेगेव गच्छतः। पतिता सागरे चाहं तिमिनक्रजशाकुले भवेयमाशु विवशा यादसामन्नमुत्तमम्। न च शक्ष्ये त्वया सार्धं गन्तुं शत्रुविनाशन। कलत्रवत् सन्देहस्त्वय्यपि स्यादसंशयः। ह्रियमाणां तु मां दृष्ट्वा राक्षसा भीमविक्रमा अनुगच्छेयुरादिष्टा रावणेन दुरात्मना। तैस्त्वं परिवृतः शूरैः शूलमुद्गरपाणिभिः भवेस्त्वं संशयं प्राप्तो मया वीरकलत्रवान्। सायुधा बहवो व्योम्नि राक्षसास्त्वं निरायुधः कथं शक्ष्यसि संयातुं मां चैव परिरक्षितुम्? युध्यमानस्य रक्षोभिस्तव तैः क्रूरकर्मभिः प्रपतेयं हि ते पृष्ठाद् भयात्ता कपिसत्तमा। अथ रक्षांस्य भीमाने महान्ति बलवन्ति च कथञ्चित्सां पराये त्वां जयेयुः कपिसत्तमा। अथवा युध्यमानस्य पतेयं विमुखस्य ते। पतितां च गृहीत्वा मां नयेयुः प्रापराक्षसाः। मां वा हरेयुस्त्वद्धस्ताद्विशेयुरथापि वा। अव्यवस्थौ हि दृश्येते युद्धे जयपराजयौ। अहं वापि विपद्येयं रक्षोभिरभितर्जिता। त्वत्प्रयत्नो हरिश्रेष्ठ भवेन्निष्फल एव तु। कामं त्वमसि पर्याप्तो निहन्तुं सर्वराक्षसान्। राघवस्य यशो हीये त्वया शस्तैस्तु राक्षसैः। अथवा दाय रक्षांसि न्यसेयुस्संवृते हि माम्। यत्र ते नाभिजानीयुर्हरयो नापि राघवौ। आरम्भस्थु मदर्थोऽयं ततस्तव निरर्थकः। त्वया हि सह रामस्य महानागमने गुणः। मयि जीवितमायत्तं राघवस्य महात्मनः। भ्रातॄणां च महाबाहो तव राजकुलस्य च। तौ निराशौ मदर्थं तो शोकसन्तापकर्षितौ। सह सर्वर्क्षहरिभिश्चक्षतः प्राणसङ्ग्रहम्। भर्तुर्भक्तिं पुरस्कृत्य रामादन्यस्य वानर। न स्पृशामि शरीरं तु पुंसो वानरपुङ्गवा। यदहं गात्रसंस्पर्शं रावणस्य बलाद्गता। अनीशा किं करिष्यामि विनाथा विवशा सती। यदि रामो दशग्रीवमिह हत्वा स बान्धवम्। मामितो गृह्य गच्छेत तत्तस्य सदृशं भवेत्। श्रुता हि दृष्टाश्च मया पराक्रमा। महात्मनस्तस्य रणावमर्दिनः। न देवगन्धर्वभुजङ्गराक्षसा भवन्ति रामेण समाहि संयुगे। समीक्ष्य तं संयति चित्रकार्मुकं महाबलं वासवतुल्यविक्रमं। सलक्ष्मणं को विषहेत राघवं। हुताशनं दीप्तमिवानिलेरितम्। सलक्ष्मणं राघवमाजिमर्दनं। दिशागजं मत्तमिव व्यवस्थितं। सहेतको वानरमुख्यसंयुगे। युगान्तसूर्यप्रतिमं शरार्चिषं। समे हरिश्रेष्ठ सलक्ष्मणं पतिं। सयूथपं क्षिप्रमिहोपपादय। चिराय रामं प्रतिशोककर्षितां। कुरुष्व मां वानरमुख्यहर्षिताम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये सुन्दरकाण्डे 37 सर्गः।